नमो नमः सर्वेभ्यः भवतां च भवतीनाम् अद्य दिवसस्य संलापशालायां हार्दिकम् अभिनन्दनं च कारयामि। अहमस्मि कुमार आदर्शः। अद्य वयं चर्चां करिष्यामः नवरात्रिः चतुर्दिवसस्य उपरि। यथा वयं सर्वे जानीमः, यत् अस्माकम् अधुना राष्ट्रे अस्माकं भारतवर्षे मन्यामहे वयं स्वस्वगृहे स्वभारतवर्षे चतुर्थदिवसे वयं माता कुष्माण्डां नमामः। तद् अद्य दिवसस्य वार्ता मातुः पर्यो भविष्यति। अस्तु, ततः पूर्वे प्रारम्भेऽस्मिन् वयम् अस्माकं ध्येयमन्त्रं पठामि। संस्कृतं नित्यं गायामः। सङ्गीता महोदय, भवती गातुम् इच्छति वा? आं, गायतु आम्। कृपया। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। ॐ सर्वमङ्गल्यमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गे क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। या देवी सर्वभूतेषु कुष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पुनरपि एकवारं भवतां च भवतीनां हार्दिकम् अभिनन्दनमस्ति। अद्य वयं चतुर्थदिवसे माता कुष्माण्डायाः कथा का अस्ति, मातुः वेशभूषा कीदृशी अस्ति, मातुः किमर्थं प्रचलिता अस्ति, मातुरूपस्य का विशेषता वर्तिता अस्ति, विभिन्नेषु विषयेषु अद्य वयं वार्तां करिष्यामः। अष्टभुजा माता कुष्माण्डा निश्चयेन तस्याः स्वरूपमपि, यथा वयं तृतीयदिवसे माता चन्द्रघण्टायाः विषये वार्तां कृतवन्तः, तस्याः रूपमपि माता चन्द्रघण्टा सदृशा एव अस्ति। यतोहि साम्यता द्रष्टुं शक्यते वयं। वर्णनं तु अहं न करिष्यामि, वर्णनं तु अस्माकं मित्राणि करिष्यन्ति, यतोहि तेषाम् उद्बोधने वयं ज्ञातुं शक्नुमः। प्रारम्भं केवलम् एतदेव वदनीयं, हि अपि श्रोतारः शृण्वन्ति कि नवरात्रिपर्वेस्मिन् सर्वेषां कृते एतत् अवसरः अस्ति कि स्वसंस्कृतेः गङ्गामध्ये प्रवेशं करणीयं। तो एतस्याः श्रृङ्खलायाः, एतस्याः संलापशालायाः अपि एतत् अस्य उद्देश्यः अस्ति कि वयमपि भारतीयसंस्कृतिं प्रति, भारतीयमूल्यानां प्रति गमिष्यामः और एकमेकं दिनं स्वीकृत्य एकस्मिन् विषये वार्तां करिष्यामः। अतः अधुना अस्माभिः सह वार्ता भविष्यति। अधुना अहं सर्वप्रथमं संगीता महोदयां प्रति आवाहनं करोमि। महोदया, कृपया मञ्चे आगच्छतु, स्वविचारान् अस्माभिः सह स्थापयन्तु। नमो नमः। अहं नवरात्रिविषये न जानामि, बहु न जानामि। अत एव अहं किञ्चित् भिन्न प्रकारे मम विचारं प्रस्तुत करोमि। अहं प्रतिदिनं सर्वमङ्गलमाङ्गल्ये वैष्णोदेवी मातरं पूजयामि। अन्नपूर्णा देवीं भोजनं यच्छन् ब्रह्मार्पणं च करोमि। यथा आदर्श महोदय यह श्रीमद्भगवद्गीता पठनं विषये उक्तवान्, अहं प्रतिदिनं 65 अध्यायान् उच्चार्यामि। अहं मन्ये अतः नवरात्रविषये विशेष पूजनं न करोमि इति पर्याप्तम् इति अहं मन्ये। परन्तु एतस्मिन् गणे आगत्य नवरात्र्याः विषये श्रुत्वा आनन्दम् अनुभूयामि। यदा भवन्तः इच्छन्ति अहं
गीतायाः पठनं सर्वेभ्यः रुच्यानुसार कर्तुं शक्नोमि। लघुतमम् अध्यायं 5 निमिषासु तथा बृहत्तमम् अध्यायं 15 निमिषासु उच्चारयामि इति वक्तुम् इच्छामि। धन्यवादः। धन्यवादाः आर्या। भवत्याः उद्बोधनम् अस्माकं कृते निश्चयेन प्रेरणाप्रदायिनी अस्ति, प्रेरणाप्रदायनमस्ति। धन्यवादः। यथा भवती उक्तवती कि भगवद्गीतामध्ये अहं चिन्तयामि द्वादश अध्यायस्य नाम अस्ति भक्तियोगः। भक्तियोगः अध्यायः बहु लघु अध्यायः अस्ति और तस्मिन् अध्याये सर्वत्र भक्तिमयं वातावरणं दृश्यते एव। तो मम और अनेक जनाः कथयन्ति यत् गीतायाः द्वितीय अध्यायः सम्पूर्ण भगवद्गीतायाः सारांश अस्ति। अतः एतदपि मम पितामहः उक्तवान् कि यदि भवान् सम्पूर्ण भगवद्गीता पठितुं ज्ञातुं न शक्यते तथापि द्वितीय अध्यायं पठितुं शक्यते। अयि भो द्वितीय अध्याय मध्ये एव श्रीकृष्णः सर्वम् उक्तवान्, सर्वाणि प्रश्नानाम् उत्तरं दत्तवान्। तथापि अर्जुनस्य जिज्ञासा पश्यतु, तादृशी जिज्ञासा निश्चयेन भवेत्। अर्जुनस्य जिज्ञासा कारणात् द्वितीय अध्यायतः 18 अध्यायपर्यन्तं भगवान् श्रीकृष्ण वार्तां कृतवन्तः। और ये प्रश्नाः अर्जुनस्य आसीत्, सः प्रश्नः केवलम् अर्जुनस्य न आसीत्, ते प्रश्नाः अस्माकं प्रश्नः आसीत्। अतः अर्जुनं प्रति वयं कृतार्थाः स्मः, अर्जुनं प्रति वयं धन्यवादः दास्यामः। यतोहि सः विभिन्नेषु विषयेषु वार्तां कृतवन्तः, नो चेत् भगवद्गीता द्वितीय अध्यायमध्ये समाप्तं भवितुं शक्यते इति। तो निश्चयेन न्यूनम् एक प्रत्येक दिवसे द्वितीय अध्यायस्य तु पारायणं भवितुं शक्यते एव। धन्यवादः संगीता महोदया। यदि अद्य तु भवती गमिष्यति 10:30 यदि कोऽपि किञ्चित् वक्तुम् इच्छति मध्ये तर्हि कृपया हस्तौच्च कुर्वन्तु। अस्तु, संवादस्य श्रृङ्खलायाम् अग्रे गन्तव्यम्। अस्माभिः सह बालासुब्रह्मण्यं महोदयाः विराजमन्तः सन्ति। अधुना महाभागान् प्रति निवेदनं करोमि, कृपया मञ्चे आगच्छतु, अस्मान् प्रेरयन्तु स्ववचोभिः। नमो नमः। अहं पुनः अनुरोधं करोमि यत् मया कृताः दोषाः सूचयन्तु। कारणं भवन्तः सत्रस्य अनन्तरमपि कर्तुं शक्नुवन्ति निजसन्देशे। अन्यथा पुनः तदेव दोषं कृत्वा वक्ष्यामि यत् भवतः संलापशालायां न सूचितम् इति। अवगतं वा? अद्य चैत्रनवरात्रस्य चतुर्थः दिवसः अस्ति। अद्य माता कुष्माण्डां पूज्यते। विश्वसृष्टेः पूर्वं यदा सर्वत्र अन्धकारः आसीत्, जीवाः अपि न आसन्, तदा देवी दुर्गा विश्वं निर्मितम् इति विश्वासः अस्ति। विश्वं निर्मितम् इति विश्वासः अस्ति। अतः एव कुष्माण्डा उच्यते। प्रपञ्चोत्पत्त्या आदिशक्ति इत्यापि उच्यते। मातुः रूपम् अतीव आश्चर्यजनकम् अद्वितीयं च अस्ति। तस्या 7 हस्तेषु कमण्डलु, धनु, बाणः, कमलः, अमृतघटः, चक्रं, गदा च अस्ति। अष्टमे हस्ते सिद्धिनिधि जपार्थं माला अस्ति। माता सिंहम् आरोहयति। माता कुष्माण्डा सौरमण्डलस्य अन्तः लोके निवसति। मातुः शरीरस्य तेजः सूर्यवत् अस्ति। तेषां तेजः प्रकाशः च सर्वदिशाः प्रकाशयति। मातरं धूपं, गन्धम्, अक्षतं, रक्तपुष्पं, श्वेत कुष्माण्डां, फलं, सूक्ष्मफलं, शुभ सामग्रीं च दद्यात्।
तस्याः पूजार्थं श्लोकाः सन्ति। वन्दे वाञ्छित कामर्ते चन्द्रार्गकृत शेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं सूरा संपूर्ण कलशं रुधिराप्लुतमेव च दधानां हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। दुर्गतिनाशिनी त्वं हि दरिद्रदी विनाशिनी जयन्दां कुष्मण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगद्धाधार रूपणीं चराचरेश्वरी कुष्मण्डे प्रणमाम्यहम्। तस्याः महामन्त्रम् अस्ति, या देवी सर्वभूतेषु मा कुष्माण्डां रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। मातुः साधकः इष्टफलं प्राप्नोति। मातृ कुष्माण्डा अर्चन्या सर्वव्याधि दोषनाशनं भवति। माता जगतां मध्ये वसति, सर्वलोकं रक्षति। मातृकुष्माण्डा पूजनेन यशः बलं धनं च वर्धते। धन्यवादः। जयतु जयतु एषः उद्बोधनः, अजयतु उद्बोधनकर्तारः अपि। निश्चयेन वयं धन्याः जाताः भवताम् उद्बोधनं प्राप्तं। महोदय, यथा भवान् उक्तवान् अत्र कि मातुः हस्ते एकम् अमृतकलशः अस्ति। मित्राणि, अधुना वार्ता कर्तुं शक्यते वयं कि अमृतकलश इत्यस्य अर्थं किमस्ति। अस्माकम् उपनिषत्सु एका सूक्तिः आगच्छति, विद्यया अमृतम् अश्नुते। अर्थात विद्या माध्यमेन एव वयम् अमृतं प्राप्तुं शक्नुमः। तो यः कलशः मातुः हस्ते विराजमानः अस्ति, तस्मात् वयम् एतत् ग्रहीतुं शक्नुमः कि विद्या अस्माकं कृते कियत् महत्त्वपूर्णम् अस्ति एव। भवान् इतोपि उक्तवान् यत् सूर्यवत् अस्ति माता, और माता सूर्यवत् एव प्रकाशं करोति सर्वेस्मिन् दिशि, सर्वेषु दिक्षु। तो एषा तु प्रेरणा अस्ति। अस्माकं संलापशालायाम् अनेक दिव्यः विराजमन्तः सन्ति, संगीता महोदयाः, वैष्णवी महोदयाः, ऋद्धिमा महोदयाः। तो यः सूर्यः अस्ति, सूर्यः सम्पूर्ण वसुधायाः सम्मानं करोति, सञ्चालनं करोति। नवग्रहेषु श्रेष्ठः अस्ति सूर्यः। और यदि माता अपि सूर्येव स्वरूपा अस्ति, तो वयं ज्ञातुं शक्नुमः कियत् शक्तिः मातुः सम्पन्ना अस्ति एव। माता अष्टभुजा अस्ति। मित्राणि, अस्माकं गृहे माता विराजमाना अस्ति, भगिनी विराजमाना अस्ति। तस्य अष्टभुजा तु नास्ति दर्शनेन, किन्तु यानि कार्याणि अष्टभुजै भवितुं शक्यते, तानि सर्वाणि कार्याणि तौ भुजौ एव ते कर्तुम् अर्हन्ति। अर्थात द्वे हस्ते एव सम्पूर्ण कार्यं ते सम्पादयन्ति। तो निश्चयेन तेषां पार्श्वे अष्टभुजा सन्ति, यतोहि अष्टदिक्षु ते एकस्मिन् समये चिन्तनं कुर्वन्ति, अनेक समयेन चर्चां कुर्वन्ति। अतः मातुः सम्मानं, यः माता गृहे अस्ति तस्याः समानः एव माता कुष्माण्डाः सम्मानः वर्तते इति मम विचारं। किञ्चित् अस्तु, अग्रे गमनीया। अन्ये अपि जनाः समागताः सन्ति, तेषां विचारं श्रुत्वा अपि वयम् अनुगृहीता भवितुम् इच्छामः। अधुना अस्माभिः सह श्रीगर्वः उपस्थितः अस्ति। गर्वं प्रति विनिवेदयामि, कृपया आगच्छतु, अत्र आगत्य स्व उद्बोधनं मञ्चे स्थापयतु। गर्व स्वागतमस्ति। बहु धन्यवादः, नमो नमः सर्वेभ्यः। अद्य बहु विशेषः विषयः अस्ति, अपि च सम्पूर्णशृङ्खला एव बहु विशेषः अस्ति। यतोहि तस्मिन् शृङ्खलायां बहु किञ्चित् अस्ति अस्माकं कृते, अस्माकम् अवबोधनस्य कृते, अस्माकं जीवनस्य विकासस्य कृते। तो एतत् सर्वम् अस्ति एव। अहं तु मम निजी अनुभवः अस्ति एवं वदामि। तर्हि अद्य माता कुष्माण्डायाः विषये वार्ता चलति। बहु रमणीयं नाम एव अस्ति। यदि पश्यामः कि कुष्माण्डा,
तो एतस्मिन् विषये अपि अहं किञ्चित् वक्तुम् इच्छामि। यतोहि कुष्माण्डा यदि वयं पश्यामः तर्हि एकः शाकमपि भवति कुष्माण्डा। लौकिके तस्य यदि वक्तुं शक्नुमः तो पेठा, अपि च आङ्ग्ले भवति वैट् मेलन्, ग्रीन् पम्प्किन् इति, अपि च ऐश् गोर्ड्, और सामान्यरूपेण तो अहम् उक्तवान् कि पेठा इत्यादि भवति, और सर्वे अहं चिन्तयामि गृहेषु खादन्ति अपि, परन्तु अहं तो बाल्यकाले न खादामि स्म, परन्तु अधुना तस्य महत्त्वं ज्ञात्वा किञ्चित् हृदयपरिवर्तनम् अभवत्। यतोहि यदि पश्यामः तर्हि सर्वप्रथमम् अहं मातुः विषये किञ्चित् वदामि, तत्पश्चात् शाकम् उपरि आगमिष्यामि। तो चैत्रमासस्य शुक्लपक्षस्य अद्य चतुर्थतिथिः वर्तते, और एतस्मिन् दिवसे वयं मातुः कुष्माण्डायाः पूजनमपि करिष्यामः। यथा सुब्रह्मण्यं महोदय उक्तवान् यत् सा जगज्जननी अस्ति, अपि च सूर्यः एव दैदीप्यमाना अस्ति, सर्वं यः अपि जगत् अस्ति तत्र प्रकाशयति। और अहं चिन्तयामि यदि एवं वार्ता अस्ति तर्हि सा एव यः अपि जीवनमस्ति सम्पूर्ण ब्रह्माण्डे, तस्य स्रोतः अपि माता अस्ति। तो एतत् सर्वम् अस्ति। अपि च एका कथा अपि अस्ति एतस्मिन् विषये, यत् किम् आसीत्, सम्पूर्ण अखिलब्रह्माण्डे अन्धकारः आसीत्। तत्पश्चात् मातुः स्मितेन, केवलं मातुः स्मितेन जगतस्य उत्पत्तिः अभवत् और ब्रह्माण्डः सक्रियः अभवत्। एवं कथा वर्तते तत्र। अधिकं तु अहमपि न प्राप्तवान्, किन्तु बहवः स्थाने केवलम् एतत् एव आसीत्। और यथा तस्याः अष्टभुजाः सन्ति, तस्य विषये अपि अत्र उद्बोधनम् अभवत्। तस्य वाहनः सिंहः वर्तते, और सा तस्याः सुन्दरभव्यस्वरूपः अस्ति एव। तर्हि अधुना किञ्चित् शाकस्य विषये वदिष्यामि, यतोहि अहं किञ्चित् अन्वेषणं कृतवान्। कुष्माण्डा यः शाकं भवति, तर्हि आचार्यचरकः यः अस्ति, सः कुष्माण्डाशाकस्य विषये उक्तवान् कि एतत् आहारद्रव्य अस्ति एकम्, और तस्मिन् विषये अपि बहु सम्यक् रूपेण रिसर्च् चलति। और अहं तो अन्तर्जाले दृष्ट्वा चकितः जातः कि कीदृशी सम्यक् रिसर्च् भवति एकस्मिन् शाकं स्वीकृत्य एव। आयुर्वेदविषये अपि शोधकार्यं चलति। तो एतस्मिन् विषये आगच्छति यत् यः कुष्माण्डा कद्दू भवति, तर्हि कद्दू खादित्वा किं भवति, सम्पूर्णशरीरे अत्यधिकं प्राणः सम्पूर्णशरीरे प्राणः भवति। यतोहि यः अपि भोजन अस्ति तस्य प्रकारत्रयं भवति। प्रकारत्रयं वयं वर्गीकरणं कर्तुं शक्नुमः। सर्वप्रथमं तु अस्ति अत्यधिकप्राणः यः ददाति, यत् भोजनं ददाति, अत्यधिकप्राणं ददाति। तर्हि अस्ति यः न्यूट्रल् अस्ति, न प्राणं ददाति न प्राणं घटनं करोति। और तृतीयम् अस्ति यः खादित्वा प्राणस्य क्षतिः भवति। तो भोजनत्रयं भवति। तो तस्मिन् कुष्माण्डाशाकं यः अस्ति, तो तत् खादित्वा अत्यधिक प्राणस्य उद्भवं भवति सम्पूर्णशरीरे। तो एतत् अस्ति। और एतस्मिन् विषये बहु सम्यक् शोधकार्यं चलति। कोऽपि हवा में वार्ता नास्ति। और एतत् खादित्वा मस्तिष्कस्य अपि विकासं भवति, और विवेकः आगच्छति जीवने, और ऊर्जास्रोतः तो अस्ति एव एषः कुष्माण्डा। अपि च कुत्रचित् अहं पठितवान् यत् यः कुष्माण्डाशाकम् अस्ति, एतत् एनर्जी अब्सॉर्ब् कर्तुं शक्नोति, अपि च एनर्जी रेडियेट् अपि कर्तुं शक्नोति एतत् शाकं। तो एतस्य किञ्चित् विशेषगुणम् अस्ति अत्र। और एतस्मिन् विषये अपि शोधकार्यं चलति, जनाः कुर्वन्ति।
और हृदयस्य कृते रक्तस्य कृते अपि च धातोः कृते बहु सम्यक् अस्ति और तस्य वृद्धिः करोति शरीरे। और अहं किञ्चित् श्लोकमपि पठितवान्, तो तत्र लिखितम् आसीत् कूष्माण्डं बृहन्नं वृषयं गुरु पित्तास्रवातनूत। अर्थात् किमस्ति कि यः अपि शरीरे वात अपि च पित्तस्य दोषः अस्ति तस्य नियन्त्रणं करोति, यतोहि तस्य तासीर् यः अस्ति शीतम् अस्ति, तो पित्तस्य नियन्त्रणमपि करोति और जीवने किञ्चित् शान्ति अपि च शरीरस्य शान्ति अपि प्रदाति एतत् शाकम्। और किञ्चित् यदि सम्बन्धः पश्यामः तर्हि माता कूष्माण्डा अनाहतचक्रतः अपि सम्बन्धिता अस्ति। और अनाहतचक्रः अस्माकं हृदये स्थितः अस्ति। और एतस्मिन् मुख्यकार्यं यदि कोऽपि साधयति तो तस्य जीवने सन्तुलनम् अपि च प्रेम और कम्पेशन् इति आगच्छति जीवने। ये अन्यजनाः सन्ति तेषां कृते अपि और स्वस्य कृते अपि तो एवम् अस्ति अत्र। तो अद्य दिवसः अस्ति, सम्यक् पूजाविधिं कृत्वा मातुः कूष्माण्डायाः किञ्चित् तत्र ज्ञानं स्वीकरिष्यामः इति उक्त्वा अहं निवर्तिष्यामि। धन्यवादः। अति उत्तमम्। अति उत्तमः, निश्चयेन सर्वोत्तमः, सम्यक् उद्बोधनः कारितं गर्वेण अत्र। मम अधुना अपि प्रश्नः अस्ति। अहं चिन्तयामि अत्र कुत्रचित् अपि चिन्तनं करोमि स्म, मातुः नाम कूष्माण्डा किमर्थमस्ति? एकवारं पुनर्वदतु। कूष्माण्डा इत्यस्य अर्थं किम् अस्ति मातुः सन्दर्भे? सम्यक् रूपेण भवान् शोधकार्यं करोतु, परन्तु यत् अहं पठितवान् तत्र अस्ति कि कु और ऊष्म और अंडा तो इति कुत्रचित् लिखितम् आसीत्। तो अस्य अस्ति कु अस्ति किञ्चित् और ऊष्म तो अस्ति हीट वार्मथ और कुत्र और अंडा तस्य अर्थः लिखितवान् कि वो अस्ति एनर्जी ऊर्जा। तो किञ्चित् वार्म ऊर्जा इति लिखितमासीत्, परन्तु मम उद्बोधने अहं न उक्तवान् कि कूष्माण्डायाः अर्थः किम् अस्ति। अहं किञ्चित् शाकस्य विषये उक्तवान्। आम्, निश्चयेन भवान् शाकस्य विषये वार्तां कृतवान् अत्र। तथैव मम मनसि एषा जिज्ञासा आगतवती, यथा कूष्माण्डा एकं फलमपि अस्ति, एकं शाकमपि अस्ति। तो मातुः नाम यथा चन्द्रघण्टा मातुः आसीत् न, कि मातुः शिरसि चन्द्र अर्ध अस्ति, घट इव अस्ति, तो चन्द्रघण्टा इति नाम्ना माता प्रचलिता अस्ति। तर्हि अन्वेषणं करणीयं निश्चयेन। यथा वयम् आम्, संगीतावर्या किञ्चित् योजयितुम् इच्छति अहं चिन्तयामि। थोड़ा हिंदी में बोलना पड़ेगा। मैंने बहुत सारे सन्यासी लोग सारंगी बजाते हैं। सारंगी इज सेम कुष्मांडा पेठा का, दे मेक इट हॉलो, उसको ड्राई करते हैं, एंड वो अंडर शेप, व्हाट यू सेड, अंडर शेप कम्स फ्रॉम देयर। दूधी, लौकी एंड दिस गॉड फैमिली को बिलोंग करते हैं। फैमिली सेम कुष्मांडा फैमिली, बट ये जो रेफर किया जा रहा है बिकॉज वो बजाते हैं और वो करते हैं, एंड इट्स इज ए वेरी गुड वेल फूड ये कुष्मांडा। तो वो अंडा जो हुआ शीत उष्ण तो हो गया पित्त, एंड इट इज एल्कलाइन इन नेचर। तो जो बोला ना बात और पित्त को कैंसिल करते हैं, क्षारीय चीज जो है पित्त को कैंसिल करती है। और ये जो शेप है ये अंडाकार इसलिए। तो इतना हिंदी में बोलना पड़ा, अब यदि दैट मच संस्कृत ना जाना भी। धन्यवाद। धन्यवादः भगिनी, निश्चयेन एषा नूतना वार्ता आसीत् अस्माकं कृते, वयम् अनुगृहीताः स्मः। निश्चयेन अहं चिन्तयामि न, अस्माकं गृहेषु कूष्माण्डा इत्यस्य फलस्य, यतोहि
पश्यतु क्षेत्रेषु कुष्माण्डः बहु भारयुक्तः अस्ति, अतः लौकी तु अस्ति उपरि गन्तुं शक्यते, किन्तु कुष्माण्डः बहु स्थूलः भवति, भारयुक्तः भवति, अतः भूमौ एव निवासं करोति। तो एकदा एका कथा आसीत्। तो एकवारं किम् अभवत्, अहं क्षेत्रे गतवान् ग्रामे, और ज्येष्ठपिता उक्तवान् कि तत्र गत्वा शाकं स्वीकरोतु। तो अहं क्षेत्रे गतवान्, एको बहु दीर्घ कुष्माण्डा फलं शाकं दृष्टवान्। अहं तस्य कर्तनं कारितवान्, बहु कष्टेन बहु परिश्रमं कृत्वा तस्य कर्तनं कृतवान्, आनीतवान् तं प्रति। सः बहु क्रोधितः जातः। यतोहि सः उक्तवान् कि एतत् फलं खादनस्य कृते नास्ति, एतस्य महत्त्वं बीजस्य कृते अस्ति। यतोहि वयं किं कुर्मः न, कि कुष्माण्डा फलं तु स्वीकुर्मः स्वभोजनस्य कृते, और एकः फलं त्यजामः कि सः दीर्घं भूत्वा बीजयुक्तः भविष्यति, और तस्य बीजं स्वीकृत्य पुनर्रोपणं करिष्यामः। तो निश्चयेन यदि जब वो सूख जाता है ना, तो बहु दीर्घाकार का भवति, और मध्ये घोल भवितुं शक्यते मध्ये। यतोहि यः अपि न्यूट्रियेण्ट्स् सन्ति, यः अपि किं वक्तुं शक्यते, पदार्थः, ये अपि लिक्विड पदार्थाः सन्ति न तस्मिन्, तो यदि वयं कर्तनं करिष्यामः तर्हि वो सूख जाएगा, और सूखने के बाद निश्चयेन सः अण्डाकारः दृश्यमानः भवति। तो अहमपि बालकालात् एषा स्मृतिः मम मनसि आगतवती। यथा वयं प्रथमदिवसात् एव वार्तां कुर्मः कि माता शैलपुत्र्याः सम्बन्धः चक्रः मूलाधार चक्रः अस्ति, माता ब्रह्मचारिणी सम्बन्धः चक्रः स्वाधिष्ठान चक्रः अस्ति, माता चन्द्रघण्टा सम्बन्धः चक्रः मणिपूर चक्रः अस्ति। अद्य अपि वयं ज्ञातवान् कि माता कुष्माण्डा सम्बन्धः चक्रः अनाहत चक्रः अस्ति। तो निश्चयेन गर्भः न केवलं मातुः विषये वार्तां कृतवान्, अपि तु कुष्माण्डा इत्यस्य शाकस्य अपि विवरणम् अत्र दत्तवान्। वयं निश्चयेन अस्य, भवान् उक्तवान् कि बहु शोधकार्यं चलन्ति स्म, निश्चयेन वयं शोधगङ्गा मध्ये गमिष्यामः, किञ्चित् अध्ययनं करिष्यामः। बाला महोदय किञ्चित् वक्तुमिच्छति? स्वागतमस्ति। न। अस्तु, अधुना अग्रे गन्तव्या, अधुना अग्रे गमिष्यामः। अस्माभिः सह किरण महोदयः समागताः सन्ति। किरण महोदयं प्रति अहम् अकारयामि, कृपया आगच्छतु, और माता कुष्माण्डायाः उपरि स्वविचारान् अस्माभिः सह साझां कुर्वन्तु। नमो नमः सर्वेभ्यः। अहं गर्भमहोदय समानं रिसर्चम् अपि कर्तुं न शक्नुमः, किन्तु अहं यत् किञ्चित् जानामि तदहं वक्तुं प्रयत्नं करोमि। माता कुष्माण्डा नवरात्रे पञ्चमे दिवसे वयं सर्वे पूजां करोति। सा अन्या नामानि सूक्ष्मा स्थूला च अस्ति। कुष्माण्डा एक अहं how to say recently, अहम् अधुनैव एकं शोधं कृतवान् आसम्। तर्हि अहं प्राप्नुमः कुष्माण्डा, तस्याः कुष्म इति संस्कृते कुम्भ इति अर्थः अस्ति, यो ब्रह्माण्डस्य प्रतिनिधिम् अपि करोति। सा ब्रह्माण्डस्य माता अस्ति। तर्हि ब्रह्माण्ड यदि पूर्णरूपेण शीतता भवति तर्हि ब्रह्माण्डं न चलति। तर्हि यदि उष्म भवति तर्हि ब्रह्माण्डं एक्टिव् भवति, चलति। तर्हि माता कुष्माण्डा सर्वजनानां आत्मशक्ति प्रदायति तथा कृपां करोति, तर्हि संसारं चलति इति एकम् अर्थः अहं पठितवान्। कुष्माण्डा देव्या मूर्ति सह सा एका यानं
श्वासनं च अधिष्ठाता भवति। वैदिककथासु एकं कथा अस्ति। कुष्माण्डा देवी पतिना शिवेन सह प्रमुख्या पत्नीं च ज्ञाता भवति। सा सृष्टि इत्यादि संरक्षणं करोति, ब्रह्माण्डं नियन्त्रयति इति। तथा पूजायां भक्त्या मातायाः ते शक्तिं सौभाग्यं प्रार्थयन्ति, तथा विभिन्नफलानि अर्पयन्ति। अहं बाल्यकाले यदा मंदिरे, दुर्गा मंदिरे, how to say when I used to go? How to say I used to go? यदा अहं गच्छन् आसम् तदा अहं दृष्टवान् कुष्माण्ड अपि मातुः भोगं ददाति। दत्तवान् आसम्? How to say? सम्यक् अस्ति। दत्तवान्। तर्हि माता गर्भमहोदय कथितवान् कि कुष्माण्डशाकं किं रूपेण संपूर्ण मानव समाज मध्ये एक महत्वपूर्ण फलं एकं शाकम् अस्ति। तर्हि माता कुष्माण्डा अपि अनेकानि दुर्गानि रूपाणि मध्ये एक महत्वपूर्ण रूपम् अस्ति। अत्र कुष्माण्डा देवी पूजां तेषां यदि ये भक्ताः माता कुष्माण्डान् प्रयत्नैः पूजां करोति, सा तेषाम् आशीर्वादं जीवनेर उच्चतर प्रगति प्राप्नुवन्ति इति अहं वक्तुं शक्नुमः महोदय। धन्यवादः महोदय, भवान् बहु सम्यक्तया अत्र चर्चां कारितवान्। निश्चयेन वयं धन्याः स्मः। भवान् विभिन्नेषु विषयेषु गत्वा मातुः अर्थं किमस्ति, लाभः किमस्ति, एतस्मिन् सन्दर्भे मम मनसि एषा जिज्ञासा अपि आगतवती। अतः भवान् उक्तवान् कि मातुः पूजां कृत्वा अस्माकं चञ्चलः मनः विरामः जातं शक्यते, अस्माकम् अस्थिरः मनः स्थिरं प्राप्नोति। तो एतत् प्रश्नं मनसि आगतवत् कि पूजा किमर्थं पूजा करणीया। तर्हि प्रश्नः आगच्छति, यदि पूजा करणीया तर्हि का विधिः अस्ति, कया विद्या सह पूजा करणीया। मित्राणि, अस्माकं साहित्येषु एकं श्लोकम् आगच्छति, अहं स्मरामि। अभिवादनशीलस्य नित्यं चत्वारि वर्धन्ति, अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। अर्थात ये अपि अभिवादनं कुर्वन्ति, ये अपि विनम्र भवन्ति और ये अपि ज्येष्ठानां, गुरूणां, देवानां पूजनं करोति, तेषां वार्तां शृणोति, तर्हि तस्य बालकस्य चतुर्षु क्षेत्रेषु वृद्धिः भवति। आयुः, विद्या, यश, बल च इति चतुर्षु क्षेत्रेषु वृद्धिः आप्नोति। तो किं भवति, अधुना तु अस्माकं देशे वयं पश्यामः अनेक मतान्तरः अपि सन्ति। एकं मतमस्ति, यः स्वीकरोति कि ईश्वरस्य प्रतिमा भवेत्। आर्यसमाजिनः अपि अस्माकं देशे एव निवसन्ति, ये कथयन्ति कि वेदेषु कुत्रचित् अपि स्थानेषु मन्दिरस्य वा मूर्तिपूजनं वर्णनं नास्ति, अतः ईश्वरस्य पूजनं न, ईश्वरस्य मूर्तिपूजनं न भवेत्।
मन्यन्ते कि ईश्वरः सर्वशक्तिशाली अस्ति, तस्य कोऽपि स्वरूपः नास्ति, सः अनन्तः अस्ति, सः अजन्मा अस्ति। और आर्य समाजस्य यः स्थापनकर्ता अस्ति दयानन्द सरस्वती महोदयः, सः तु सम्यक्तया द्वितीय नियमेषु वर्णनं करोति कि ईश्वरस्य कानि कानि गुणानि सन्ति। तो यतोहि सः कथयति कि मूर्तिमध्ये ईश्वरस्य सीमित न करोतु, ईश्वरः तु अनन्तः अस्ति। तथैव भर्तृहरि महोदय अपि स्वनीतिशतके प्रारम्भे श्लोके वदति दिक्कालादिनवच्छिन्नात् चिन्मात्रमूर्तये स्वानुभूत्यैकमानाय नमः सन्ताय तेजसे। अर्थात यः ईश्वरः दिक्कालतः मुक्तः अस्ति। अस्माकं पार्श्वे दश दिशाः सन्ति, अस्माकं पार्श्वे त्रयः कालाः सन्ति, भूतकाल, भविष्यकाल, वर्तमानकाल। तो दिक्कालादिनवच्छिन्नात् यः ईश्वरः दिक्कालात् मुक्तः अस्ति। दिक्कालादिवक्षिणा चित्रमात्रमूर्तये, अस चित्तमात्रमेव अस्ति। अस्माकं यथा चित्तम् अस्ति न, अस्माकम् आत्मा अस्ति, तत् मात्रमेव तस्य स्थापनमस्ति। स्वानुभूत्यैकमानाय नमः सन्ताय तेजसे। तस्य स्मरणं कथं भवितुं शक्यते? तस्य स्मरणम् अनुभवं रूपी भवितुं शक्यते। यदि भवान् अनुभवं कर्तुं शक्यते न, तर्हि ज्ञातुं शक्यते कि कोऽपि ईश्वरः शक्तिवान् नास्ति। अतः यदि कोऽपि कथयति न कि दर्शयतु कुत्र अस्ति ईश्वरः, अहं दर्शयितुम् इच्छामि, कृपया दर्शयतु, तो अनेन प्रकारेण ईश्वरस्य दर्शनं भवितुं न शक्यते। यतोहि ईश्वरः अनुभूतिविषयः अस्ति, ईश्वरः द्रष्टव्यविषयः नास्ति। यथा वयं सर्वदा कुर्मः, यत् अस्माकं ये अपि ज्येष्ठाः सन्ति, अस्माकं ये अपि गुरवः सन्ति, तेषां समक्षे कदापि वयं कठोर भविष्यामः व्यवहारात् वा तस्य अवहेलनं कुर्मः, किन्तु मूर्तिसमक्षे गत्वा वयम् अभिवादनं कुर्मः। तो एकदा मम माता एकां वार्ताम् उक्तवती कि वयम् ईश्वरस्य कृते किमर्थं प्रसादम् अर्पणं करिष्यामः। वयम् ईश्वरं प्रति प्रसादम् एवम् अर्पणं करिष्यामः यतोहि ईश्वरः तस्य पानं न करोति, तस्य स्वीकारं न करोति। आम्, वयं जानीमः भाव आगच्छति ईश्वरस्य तस्मिन् प्रसादे, और सः प्रसादः शक्तिशाली अपि भवति, किन्तु साक्षात् रूपेण यदि 10 मोदकानि सन्ति तो तस्मिन् पात्रे 10 मोदकानि भविष्यन्ति। यस्मिन् दिवसे ईश्वरः खादितुं प्रारम्भं करिष्यति, ईश्वरः खादिष्यति, तर्हि कोऽपि जनः अर्पणं न करिष्यति ईश्वरस्य मन्दिरेषु अपि। तो एषा सत्यता अस्ति अस्माकं समाजस्य। या मम माता एकदा उक्तवती, तो बहु प्रभावी वार्ता आसीत्। गर्व किञ्चित् वक्तुम् इच्छति तस्मिन् सन्दर्भे चिन्तयामि अहम्। न, मम प्रश्नः आसीत् एकं, तो किञ्चित् वो भवति सन्देहः यत् कुष्माण्डम् अस्ति और ब्रह्माण्डम् अस्ति, तो अत्र अण्डं यः अस्ति तस्य अर्थः किमस्ति? आकार एव? आम्, यथा वयं जानीमः कि अस्माकं यत् अपि गैलेक्सी अस्ति तस्य इक्लिप्स् इट् शेप् अस्ति, सर्कुलर् नास्ति, स्फेर् नास्ति, तो अण्डाकारः तस्य शेप् वक्तुं शक्यते। अस्तु, सम्यक्। एषा एव जिज्ञासा आसीत् वा? आम्। आम्, साधु। अस्तु, महोदय, तो वयं सर्वे अत्र उक्तवन्तः। प्रयत्नं करोमि। महोदय, एक कथा अहं शृणुयामः। सा कथा अस्ति मार्कण्डेय ऋषि। how to say about Markandeya Rishi? मार्कण्डेय ऋषेः विषये। मार्कण्डेय ऋषेः विषये एकं कथा अहं श्रुतवान्। यत्र मार्कण्डेय ऋषयः पिता दृष्टवान् तस्य पुत्रस्य जन्म पश्चात् केवल 5 वर्षपर्यन्तम् आयु अस्ति। तर्हि मार्कण्डेय ऋषयः पिता एकम् उपायं सोचनं करोति। सः अनेकानि सन्त समागमे गत्वा उपायं किं रूपेण मम पुत्रः आयु वर्धति इति। तर्हि
एक साधु एकम् उपाय बधितवान् कि यदि यदि तव पुत्र सदैव साधु समीपे गत्वा दंडवतं यथा प्रणामं करोति तस्य आयु वर्धयति तर्हि स शिवमन्दिरे शिवालयं गत्वा शिवं पूजनं करोति यथा महामृत्युञ्जय मन्त्रं जपं करोति यदा साधुं दृष्टयति तर्हि साधुम् अपि दंडवत् प्रणामिति करोति तस्य प्रभावे मार्कण्डेय मुनि अष्टचिरञ्जीवी मध्ये एकं भवति। अहं कुमार महोदयस्य आदर्श महोदयस्य विषये जे जनाः गुरुवर मातृ पितृ देवान् प्रणाम करोति सम्मानं करोति तस्य आयु धन यशो बलम अपि वृद्धि भवति। अहं समर्थनं हाउ टू से समर्थन करने के लिए हाउ टू से दैट टू सपोर्ट योर स्टेटमेंट समर्थनाय अहं भवतः समर्थनाय यह कथाम् अपि वदामि। अहो भाग्यः मम धन्यवादः विशेष आभारः किरण महोदयं प्रति बहु उत्तमां कथां भवान् अत्र श्रावितवान्। तो अद्य वयं सर्वे जनाः स्वस्ववार्ताः उक्तवन्तः। इतोपि यदि भवतां कोऽपि विचारः अस्ति वा कोऽपि किञ्चित् वक्तुम् इच्छति नवरात्रिविषये माता कुष्माण्डा विषये वार्तां कृतवन्तः अन्तर्राष्ट्रीयविषयेषु किन्तु विषयेन सम्बन्धः एव यथा अस्माकं नारीणां विषयः अस्ति मातॄणां विषयः अस्ति तेषु विषयेषु वयमपि वार्तां कर्तुं शक्नुमः। यथा देवी पुराण अपि अस्माकं पार्श्वे एकः अस्ति। अस्माकं वयं जानीमः कि अनेक पुराणाः विद्यमन्तः सन्ति तेषु पुराणेषु एक देवी पुराण अपि अस्ति और अहं चिन्तयामि देवी पुराण मध्ये मातुः विभिन्न कथाः असंग्रहिताः सन्ति। अहं तु कदापि न पठितवान् किन्तु तस्य नाम जानामि अहं निश्चयेन एकवारम् उद्घाट्य यतोहि तस्मिन् पुराणे सर्वं वर्णनम् आगच्छति माताः उत्पत्ति कथम् अभूत् एतत् अपि कथा आगच्छति देवी पुराण मध्ये एव कि सर्वप्रथमं माता एव जन्म भूतवती तत्पश्चात् तस्याः प्रभावात् एव ब्रह्मा विष्णु शिवः जन्म जातः। तत्पश्चात् सा त्रिभक्ता भूत्वा सरस्वती लक्ष्मी पार्वती काली रूप धारितवती और विष्णुना सह लक्ष्मी ब्रह्मदेवेन सह माता सरस्वती और शिवेन सह माता पार्वती गतवती। तो एषा कथा अपि तत्र वर्णिता अस्ति। अतः सृष्टिः उत्पन्नकर्त्री अपि अस्माकं माता एव अस्ति, माता दुर्गा एव अस्ति। आम्, गर्व किञ्चित् वक्तुम् इच्छति स्म। यथा सुब्रह्मण्यं महोदय उक्तवान् कि यदि कोऽपि त्रुटिः भवति तर्हि अहं किञ्चित् यतोहि भवान् उक्तवान् तस्मात् कारणात् एव अहं किञ्चित् नोटिस् कृतवान्। प्रथमं तु अस्ति यत् भवान् उक्तवान् नवरात्रस्य, तो अहं चिन्तयामि कि स्त्रीलिङ्गे नवरात्र्याः भवति वा नवरात्रेः भवति। अत्र किञ्चित् अवबोधनीयं यथा नवरात्रम् अस्ति न, नवरात्रमध्ये द्विगु समासः अस्ति। नवरात्रम् अपि एकः शब्दः अस्ति किन्तु अधुना तु विचित्रम् वदिष्यामि। तर्हि सम्यक् अस्ति यदि एवं रात्रमपि शब्दः अस्ति। भवान् एव किञ्चित् वदतु। न अधुना अहं संशय जातः। यथा वयं तस्य विग्रहं करिष्यामः तो नवानां रात्राणां तु किञ्चित् न भवति। रात्रि तु स्त्रीलिङ्ग शब्दः अस्ति न, तो यदि वयं नवरात्रं कर्तुं शक्नुमः तर्हि कथं विखण्डनं करणीयं, विच्छेदः भविष्यति। तो एतत् विषये पठिष्यामः कि नवरात्रं शब्दम् अस्ति वा नास्ति अस्माकं पार्श्वे। सम्यक् इति एव। क्षम्यताम्, अहमपि दृष्टता कर्तुम् इच्छामि।
गोशाम् अहं नवरात्रि इति शब्दः न दृष्टवान्। नवरात्र अस्ति, नवरात्रि नास्ति, नवरात्रि अस्तु नास्ति. अस्तु अस्तु So we will leave it to Kumar Adarsh to do further research. न सर्वे जनाः अनुसरणं कुर्वन्ति। वयम् अस्माकं महाविद्यालये अनेक वैयाकरणाः आचार्याः विद्यमन्तः सन्ति। तान् प्रति एषः प्रश्नः निश्चयेन गमिष्यति। क्षम्यतां बाला महोदय, अहमपि किञ्चित् नोटिस् कृतवान्। अहं दृष्टां करोमि, किन्तु एकदा भवान् उक्तवान् कि सर्वदिशायाम् एवं वा, तो भवान् उक्तवान् वा सर्वदिशायां सब दिशाओं में इति? सर्वदिशाः, दिशा, सर्वदिशा दिशा तो is एवं a भवति न कि पुल्लिङ्गं शब्द. एवं भवति। आम्, दिशा इत्यस्य मूलशब्दः अस्ति दिक्। ककारान्त अस्ति दिक्। दिक् दिशौ दिशः इति शब्दः भवति। सप्तमीविभक्त्याम् एकवचने दिशि भवति, दिशि च सप्तमीविभक्ति बहुवचने भवति, दिक्षु दिक्षु भवति। तो एतदपि कर्तुम् एतदपि ध्यातव्यम् अग्रे। धन्यवादः. यदि भवन्तः रिकार्डिङ्ग् श्रवणं करिष्यन्ति न, तो अहं गारण्टी दातुम् इच्छामि कि बहु दोषाः तु अनेक दोषाः तु अहं करोमि, किन्तु अधुना अपि मम एतत् एव मतम् अस्ति कि आम्, दोषानां निमील्यं तु करणीयं, किन्तु दोषानां सह दोषेण सह भूत्वा कदापि वार्ता न अवरोधनीयं। निमील्य कार्यं तु निश्चयेन करणीयं, सम्भाषणं परिष्कारं करणीयम्। आम्, परिष्कारं और मध्ये मध्ये परिष्कारं करणीयम्। एवं तु नास्ति कि ज्ञात्वा अपि अशुद्धि करिष्यामः तर्हि अस्माकं मूर्खता अस्ति न, वयं ज्ञात्वा अपि अशुद्धिं कार्यं कुर्मः, तो एवं न करणीयम्। भगवद्गीता मध्ये यत् ज्ञानं भगवान् श्रीकृष्णः अर्जुनं प्रति दत्तवान्, तेषु ज्ञानेषु अपि एषा यथा सः त्रयगुणानां विषये वार्तां कृतवान्, राजसिक, तामसिक और सात्विक इति गुणाः सन्ति। अहम् एकदा अत्र अधुना एव आन्लैन् माध्यमेन पठितवान् यत् मातुः त्रयः देव्यः सन्ति अस्माकं परम्परायां, माता सरस्वती, माता लक्ष्मी, माता दुर्गा च त्रयः देवाः अपि सन्ति, भगवान् विष्णु, भगवान् ब्रह्मा, भगवान् शिवः। तो तत्र लिखितम् आसीत् कि ब्रह्मः सात्विकः, सत्त्वगुणप्रधानः, विष्णुः राजसिक गुणप्रधानः, तो शिवः तामसिक गुणप्रधानः। तथैव देवीनां देवीभिः सह अपि माता सरस्वती सत्वगुण प्रधाना अस्ति, माता लक्ष्मी राजसिक गुण प्रधाना अस्ति, और माता सरस्वती, माता दुर्गा, माता काली, यतोहि माता काली रक्तपानम् अपि करोति, माता काली क्रोधम् अपि करोति, माता काली संहारम् अपि कारयति। अतः माता तासु तामसिक गुणाः प्रधानाः सन्ति। अहं न जानामि अस्य व्याख्या किमर्थं करणीया, किन्तु यथा अहं तत्र पठितवान्, अहं अत्र सूचितवान् अहम्। इतोपि एका वार्ता, यथा गर्भोक्तवान् कि अन्वेषणं करणीयं कुष्माण्डा इत्यस्य अर्थं किम् अस्ति। अहम् अधुना एव आन्लैन् सर्च् कृतवान्, तर्हि तत्र वार्ता मम पार्श्वे आगतवती, किन्तु अहं सहमत नास्मि। अधुना अपि अहं सहमत नास्मि तयाः वार्तया। तत्र लिखितम् आसीत् कि कुम्हड़ कोऽपि पशु अस्ति, और कुम्हड़ इत्यस्य, कुम्हड़ वा कुल्हड़ इति वक्तुं शक्यते, किञ्चित् अस्ति, सर्च् कर्तुं शक्यते। तस्य संस्कृतनाम कुष्माण्ड अस्ति, कुष्माण्ड इति। और माता तस्य बलि बहु प्रिय अस्ति, अतः माता कुष्माण्डा इति उच्यते, कि यतोहि तस्य पशुः बलि माता प्रिया अस्ति। एतत् प्रश्नम् अहं कर्तुम् इच्छामि सर्वान् प्रति। अस्माकं कक्षे एकं मित्रम् अस्ति अस्माकं, यः बङ्गप्रदेशात् आगच्छति। सः कथयति कि अस्माकं राज्येषु बलिप्रथा नियमम् अस्ति। अधुना अपि यथा मातृपूजनं भवति, कालीमाता पूजनं भवति, तत्र बलि दातव्यं। तो भवतः कीदृशाः विचाराणि सन्ति? भवतः अहं ज्ञातुम् इच्छामि, श्रोतुम् इच्छामि। कृपया भवन्तः अपि स्वविचारान् अस्मिन् विषये स्थापयन्तु। बलिप्रथा करणीया वा मातुः प्रसन्नकरणस्य कृते?
कृपया आमां There are some वदतु established वदतु traditions. सुब्रह्मण्य महोदय कृपया There are some established traditions. So, aham, vayam, tena, krite, kartavyam, asti. We cannot break the traditions. Like, for example, Kamakhya Mandire Bali Pradhanam Asti. महोदय अहं किञ्चित् वदामि अहं श्रुतवान् कि ब्रह्मा सत्त्वगुण न किन्तु रजगुण अस्ति भगवान् विष्णु सत्त्वगुणप्रधान अस्ति ब्रह्मा एव रजगुण शिव एव तमगुण किन्तु ये त्रिदेव सन्ति ते त्रिगुणान् अधिष्ठाता सन्ति ते त्रिगुण प्रभावेन न चलति किन्तु ते त्रिगुण हाउ टू से चलाते हैं हाउ टू से दे डायरेक्ट चालयन्ति निर्देशयन्ति ते ते त्रिगुण निर्देशयन्ति वा चालयन्ति ते त्रिगुणातीता सन्ति तर्हि नाम त्रिगुणातीत गुणातीत इत्यादि नामेन ज्ञायते था जायते तर्हि भवान् पृष्टवान् कि बंगदेश तथा अनेक विभिन्न परंपरा सन्ति ते बलि प्रथा चालयन्ति किम् एतत् उचितं वा उचितं न किन्तु अहं मम दृष्टि एव बलिप्रथा उचित नास्ति किं कृते तथा कस्य जनान् उचितं नास्ति ते जनान् ये जनान् सत्त्वगुण प्रधानमस्ति ये जनान् how to say those who want to get liberated from the modes of nature ये अपि जनाः मोक्ष प्राप्तुम् इच्छन्ति हाँ ये जना मोक्षं प्राप्तुम् इच्छन्ति ते तामसिक तथा राजसिक जीवनं त्यागं करोति किन्तु बलिप्रथा तामसिक पूजनम् अस्ति तामसिक पूजनं कृत्वा अहं कदापि न मोक्षं वयं मोक्षं प्राप्तुं न शक्नुवन्ति किन्तु एकं विचारम् अस्ति तामसिक पूजनम् अपि कृत्वा ते सिद्धिं प्राप्तुं शक्नुवन्ति विभिन्न सिद्धि अस्ति how to say siddhi how to say there are different types of siddhis अनेक सिद्धयः सन्ति अनेक सिद्धयः सन्ति सिद्धय मध्ये अणिमा महिमा लघिमा प्राप्ति प्रकाम्य अशित बशित प्रमुख अष्टसिद्धयः सन्ति तर्हि ये जनाः सिद्धय प्राप्नुम् इच्छन्ति ते तामसिक राजसिक पूजामपि करोति भगवद्गीता मध्ये भगवान् श्रीकृष्ण वदति देवान् देवयजो यन्ति पितॄन् यान्ति पितृव्रतः भूतानि यान्ति भूतेज्य मद्भक्ता यान्ति मामपि जे पितृभक्ता सन्ति ते पितृलोकं गच्छति जे ये जनाः भूतप्रेतं पिशाचम् इति पूजां ध्यानम् इति करोति ते पितृलोकं तथा भूतप्रेत योनिं प्राप्नुवन्ति
जे जना भगवान कृष्णस्य ईश्वरस्य भगवान विष्णवे इत्यादि भक्तिं करोति ते भगवान विष्णु लोक तथा वैकुंठ लोकं प्राप्नुवन्ति इति भगवान श्री कृष्ण अर्जुनस्य हाउ टू से अर्जुन को भगवान श्री कृष्ण अर्जुने वदति अर्जुनम वदति अर्जुनम हाँ भगवान श्री कृष्ण अर्जुनम इति वदति इति मम विचार अस्ति। अति उत्तमम्। गर्वस्य अपि वयं ज्ञातुम् इच्छामः। सम्यक् वार्ता जनाः कृतवन्तः। अपि च एतत् अहं मन्ये यत् यदि प्राचीनकाले यदि आसीत् अपि कोऽपि जनाः विधि एतत् स्वीकृत्य पूजामपि कुर्वन्ति स्म, परन्तु अहं चिन्तयामि यत् अस्य प्रयोजनम् अपि च यत् अपि प्रकल्पम् अस्ति एतस्य आधुनिकसमये अपि च एतस्मिन् समये किं प्रयोजनम् अस्ति एतस्य, यतोहि प्रयोजनम् एकं तत्र यदि वयं पश्यामः लक्ष्यमेकं यदि अस्ति कोऽपि तर्हि तस्मिन् एवम् एव अस्ति न कि यः माता अस्ति तस्य सन्तुष्ट्याः कृते करणीयं वा सा वरं दास्यति वा सा प्रसन्ना भविष्यति, एतत् एव सर्वे जनाः मन्यत् स्वीकृत्य पूजां कुर्वन्ति और यः अपि फल इच्छन्ति तस्य कृते एव अस्ति यः अपि अस्ति। तो एतत् अपि किञ्चित् चिन्तनीयं यत् यदि कोऽपि पशुं हत्वा कि माता सन्तुष्टः भविष्यति वा केवलम् अस्माकं कृते एव करणीयं। यथा कुमार महोदय भवान् उक्तवान् कि यस्मिन् दिवसे भगवान् भोजनं स्वीकरिष्यति तस्मिन् दिवसे जनाः अर्पणं न करिष्यन्ति। तो तत्र अपि किञ्चित् सूक्ष्मरूपेण वार्ता अस्ति यत् जनाः स्वखादनस्य कृते एव समर्पणं करिष्यन्ति, अर्चनं करिष्यन्ति। तो यदि एवं वार्ता अस्ति कि यदि अहं तस्य भक्षणं कर्तुम् इच्छामि, यः अपि अहं बलिं ददामि, यदि तस्य अहं भक्षणं कर्तुम् इच्छामि, यदि एवं मनसि वार्ता अस्ति तर्हि तो तस्य कोऽपि प्रयोजनं सिद्धिं न अस्ति। एतत् तो केवलं जीवाया स्वादस्य कृते जनाः कुर्वन्ति। तो अत्र समस्या भविष्यति। यतोहि अहं तो अधिकं न जानामि। यथा किरण महोदय उक्तवान् कि तामसिक पूजा अपि भवति, अहं जानामि कि तान्त्रिक मध्ये अपि बहवः विधयः सन्ति और बहु प्रकाराणि सन्ति यस्मिन् सिद्धिं वयं प्राप्नुमः, जनाः प्रयत्नं कुर्वन्ति। तो बहवः मार्गाः वर्तन्ते। तो अहं चिन्तयामि तत्र प्रयोजनं सिद्धिं भवितुं शक्यते, परन्तु एतत् सर्वं मास् लेवल् पर भवति, केवलं बङ्गप्रदेशे न भवति। अपि च उत्तराखण्डे बहवः क्षेत्राणि सन्ति तत्र भवति, हिमाचलप्रदेशे अपि भवति और अनेक स्थानेषु भवति एतत् सर्वं। और तो एतत् अस्ति, परन्तु अहं चिन्तयामि कि एकवारं चिन्तनीयं कि प्रयोजनं सिद्धिः भवति वा न भवति वा केवलं स्वभक्षणस्य कृते वयं कुर्मः, एतत् अस्ति। धन्यवाद गर्वः। सुब्रह्मण्य महोदयः अस्माकं कृते आदरणीयाः सन्ति। तथापि सुब्रह्मण्य महोदय, वयम् अधुना बालकाले स्मः, सर्वदा वाद-विवाद कुर्मः, विवादपि भवति, वादपि भवति, संवादपि भवति। तर्हि मनसि केचन प्रश्नाः आगच्छन्ति। भवान् उक्तवान् कि किमस्ति, सम्प्रदाय अस्ति और कोऽपि कालजयी प्रक्रिया। One of the names Kamakya. Lalita, it is there in Lalita Sahasranam. Bali Priya. जी, बलि प्रिया। भवान् उक्तवान् कि परम्परा अस्ति। अहं द्वौ मतानि, द्वौ त्रय मताः अत्र वक्तुम् इच्छन्ति। एषा वार्ता चिन्तयन्तु, भवन्तः सर्वे चिन्तयन्तु। वयमपि ईश्वरेण एव कृतः सन्ति, पशवः अपि ईश्वरेण एव कृतः सन्ति। मातुः द्वौ सन्तानः स्तः,
किं संतान संतान मध्ये भेदः भवति वा? एका माता या गृहे निवसति सा भेदं करोति वा? सा भेदं न करोति। तथैव ये ईश्वराः सन्ति ते किमर्थं भेदा करिष्यन्ति मानवपुत्रेषु पशुपुत्रेषु च? एतत् प्रश्नम् अहं कर्तुम् इच्छामि। किमर्थम् एकस्य पुत्रस्य बलिं स्वीकृत्य माता प्रसन्ना भविष्यति और एकं पुत्रं प्रति वरदानं दास्यति? एषा मनसि आगच्छति वार्ता। महोदय, एतस्याः बलिः कारणात् एव अस्माकं देशे नूतन सम्प्रदायः जन्म प्राप्तः। बौद्धः, जैनः तेषां जन्म एतस्मात् कारणात् एव भवति, यतोहि वयं बलिप्रथायाः समर्थन कर्तारः स्मः। तथापि अधुना मम मनसि एषा वार्ता आगच्छति, यथा गर्वः उक्तवान्, दुष्कर्मं करणीयम्, असम्यक् कार्यं करणीयं, किन्तु वदनीयं कृष्ण अपि छल कृतवान् अतः अहमपि करोमि। अर्थात् ईश्वरस्य मोहर स्थापनीयम्, ईश्वरस्य टैग स्थापनीयम्। तो मांस भक्षणं कर्तुम् इच्छामि, किन्तु एषः मांस नास्ति, एषः तु प्रसाद अस्ति, मातुः टैग अस्ति, ततः ग्रहणं करिष्यामि। वाह, सुस्वादु जिह्वाः, जिह्वाया तृष्णाया कृते भगवान् बलि ददाति और ईश्वरम् अपि लाञ्छित करोति कि ईश्वरः बलि इच्छति, ईश्वरः तु कदापि ग्रहणं न करोति। अधुना अपि एषः प्रश्नः आगच्छति कि यदा जनाः कथयन्ति न कि वेदेषु बलिप्रथायाः वर्णनम् अस्ति, तो अनेक जनाः विरोधं कुर्वन्ति, न वेदेषु तो कुत्रचित् अपि बलिप्रथा वर्णनं नास्ति। तथैव और अनेक पश्चिम विद्वांसाः सन्ति, सायण भाष्य मध्ये अपि गर्भः तु एकस्मिन् दिवसे मम प्रति किञ्चित् प्रेषितवान् कि पश्यतु एतस्मिन् मन्त्रेषु बलिप्रथा अस्ति वा नास्ति। अहं सायण भाष्य दृष्टवान्, सायण भाष्य मध्ये लिखितम् अस्ति कि इन्द्रः वृषभानां मांसं स्वीकरोति, किन्तु दयानन्द महोदय भिन्न व्याख्यां करोति। दयानन्द महोदय किञ्चित् भिन्नं व्याख्यां कारितवान् कि मांसभक्षणस्य व्यवस्था नास्ति। तो वेदो अखिलो धर्म मूलम्, अस्माकं वेदा एव धर्माणां मूलं सन्ति, तो तत्तु बलिप्रथा वर्णनं नास्ति, तथैव किमर्थं करणीया? और परम्पराया निर्वहणं सर्वदा करणीया वा? सती प्रथा अपि एकस्मिन् काले परम्परा आसीत्, बाल विवाह अपि एकस्मिन् समये परम्परा आसीत्। किं तस्याः परम्परायाः निर्वहणम् अधुनापि करणीया वा? न करणीया। अर्थात् समय अनुसारं, खंड अनुसारं, वृत्ति अनुसारं, विवेक अनुसारं अस्माकं परम्परासु अपि परिवर्तनम् अपेक्षते। अयि भो, सृष्टेः नियमम् अस्ति, चेञ्ज ऑफ नेचर, परिवर्तनं तु संसारस्य सृष्टेः नियमं विद्यते अस्ति, तर्हि किमर्थं न अत्र प्रयोजनम् अस्ति? अतः ये अपि युवानः सन्ति, अतः ये अपि अस्माकं पितामहः सन्ति, अस्माकं पितृपिताः सन्ति, ते तु बालकालात् दर्शनं कृतवन्तः कि बलिप्रथा भवति, अतः तेषां भावना अपि सम्बन्धः अस्ति, अस्माकं भावना अस्ति तत्र कि मातुः पूजनं बलिमाध्यमेन करणीयं। किन्तु ये अपि युवानः सन्ति, ये अपि पठन्ति, वेदम् आचरन्ति, ते अपि एकदा भगवान् सिद्धं करोति कि वेदेषु बलिप्रथा नास्ति और भगवान् कामाख्या मन्दिरे गत्वा बलि अपि ददाति। तर्हि द्वैधी भावः, स्ववचने द्वैधी भावः, स्वमते द्वैधी भावः, स्वकार्ये द्वैधी भावः, स्वविचारे द्वैधी भावः, स्वसंस्कारे द्वैधी भावः, तर्हि तु बहु सम्यक्तया, बहु लघु प्रयासेन ये अस्माकं शत्रवः सन्ति, ये अस्माकं इतर विचारकाः सन्ति, ते तु आक्षेपं करिष्यन्ति एव। एकस्मिन् स्थाने किञ्चित् वदति, द्वितीय स्थाने गत्वा किञ्चित् वदति एव। तो एषा वार्ता सर्वदा एव मनसि आगच्छति। और इतोपि अस्ति बाला महोदय, किरण महोदय, कि नवरात्रि मध्ये तु अहं मांसं न खादामि, नवरात्रि पश्चात् खादिष्यामि अहम्। अयि भो, किमर्थं नवरात्रि मध्ये? क्या तुम भगवान पे कृपा कर रहे हो क्या कि नवरात्रि में नहीं खा रहे हो? हम प्रश्न इच्छामि किं भगवान भगवतः उपरि कृपा करोति वा? अहम् अनेक जनाः श्रुतवान्, न नवरात्रि मध्ये अहं कदापि मांसभक्षणं न करोमि। किमर्थं न करोति? और एका अपि वार्ता अस्ति, मंगलवासरे शुक्रवासरे न खादनीयम्, यतोहि मंगलवासरे हनुमतः दिवसः अस्ति। अच्छा, बुद्ध ने कुछ पाप किया है क्या? बुध दिवस किञ्चित् पाप कृतवान् वा? यतोहि तस्मिन् दिवसे भवान् मांसभक्षणं करोति और मंगल बहु पुण्यं कार्यं करोति वा? भवान् तस्मिन् दिवसे न खादति। अर्थात् कस्मिंश्चिदपि विचारे कोलाहलं भवति, हृदयेषु मनसि च द्वन्द्वं भवति। व्यक्ति निर्णय कथं करोति? व्यक्ति निर्णय तथा एव करोति यथा
हृदय मनसि एकात्म एक रूपता आगच्छति। डिबेट भवति भो, एषा तर्क ददाति, एषा अपि तर्क ददाति, और यस्य तर्कं वयं किं स्वीकुर्मः, वयं तस्य मतस्य स्वीकारं करिष्यामः, यस्मिन् मते अस्माकं लाभाः सन्ति। तो हृदय उक्तवान् कि न न, पशु मध्ये अपि भगवान् शङ्कराचार्य उक्तवान् सम्पूर्ण विश्वे ब्रह्म अस्ति, सर्वत्र अहं ब्रह्म अस्मि, पशु मध्ये अपि ब्रह्म अस्ति, मम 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 मयि अपि ब्रह्म अस्ति। तर्हि एकः ब्रह्म द्वितीय ब्रह्मस्य हत्यां किमर्थं करोति यदि द्वौ समानमेव अस्ति? एतत् प्रश्नमस्ति। तर्हि मनः किं गच्छति, न रे, आहार निद्रा भय मैथुनं च समानेतत् पशुभिः नराणां, धर्म एव एकः विशेषः, तथैव मनुष्याः। अंतिमं विस्मृतवान् अहम्। अर्थात कि पशु मध्ये तु आहार अस्ति, निद्रा अस्ति, भय अस्ति, मैथुन अस्ति, किंतु भवतः पार्श्वे धर्म अस्ति। तर्कं दत्तवान्, अरे वो तुच्छ है, मैं महान हूं, चलतु खादतु तस्य। डिबेट जितवान् मनः। अधुना मांसभक्षणं करोमि। अयि भो, अहं बहु दृष्टवान्, यदि कोऽपि पशु अस्ति, किन्तु पशु यदि मानवताश्रमं करोति, एक डॉल्फिन अस्ति, स समुद्रे एकस्य जनस्य सहायता कृतवती। एक कपि अस्ति, वानरः अस्ति, सः मनुष्यस्य कृते सेवां करोति, मनुष्यस्य कृते किञ्चित् जलम् आनीत्य तस्य पिपासा श्रान्तं कृतवान्, सः मनु अस्ति। यतोहि मनुष्यता शरीरात् न भवति, मनुष्यता भावात् भवति, भावे मनुष्य आगच्छति। अतः यदि शरीरवत् अहं पशु अस्मि, किन्तु मनसा अहं मानव अस्मि, तर्हि सः पशु अपि मानव अस्ति। और यस्य पार्श्वे मानव शरीर अस्ति, किन्तु विचारः पशुवत् अस्ति, ते पशवः एव सन्ति इति अस्माकं शास्त्राः अपि कथयन्ति। तो शास्त्रेषु एव द्वयोः मतौ वर्णितौ स्तः। अतः ये अपि विवेकिनः सन्ति, ये अपि ज्ञानिनः सन्ति, ये अपि अध्ययनं कुर्वन्ति, तेषाम् एतत् कर्तव्यम् अस्ति कि अस्माकं चिन्तनेषु, अस्माकं पठनेषु च, अस्माकं क्रियाकलापेषु च, अस्माकं क्रियान्वयनेषु रीडिंग मध्ये और इम्प्लिमेंटेशन मध्ये द्वैधीभाव न भवेत्। यत् पठति तस्य अनुसरणं करोतु एव। अतः वयं बहु अन्यत्र गत्वा यत् वार्ता आवश्यकी अस्ति, यतोहि अस्माकं संलापशालायां प्रयोजनम् अस्ति, वयं विभिन्नेषु विषयेषु वार्तां कुर्मः। वयं बलि मातुः विषये वार्तां कृतवन्तः। तो अहं सर्वेषां मतानां किं कथयामि, सम्मानं करोमि, किन्तु मम किञ्चित् तर्काणि सन्ति। मम तर्काणाम् उत्तरं ददातु, अहम् उत्तरम् इच्छामि। यदि सन्तोषम् उत्तरं प्राप्स्यामि, अहं भवतः मतं स्वीकरिष्यामि। इति तु संवाद प्रक्रिया अस्ति अस्माकं भारतीय डिबेटिंग सिस्टम, इंडियन नॉलेज सिस्टम मध्ये, इंडियन डिबेटिंग सिस्टम मध्ये, कि यदि कोऽपि बौद्धः सन्ति, ते युद्धं न कुर्वन्ति, ते नूतनं पुस्तकं लिखित्वा वेदान्तस्य खण्डनं करोति। तर्हि अद्वैत वेदान्ते किं करोति, सः एकं नूतनं पुस्तकं लिखित्वा बौद्धमतस्य खण्डनं करोति। अर्थात् खण्डनेषु अपि लेखनकार्यस्य प्रक्रिया, ज्ञानस्य प्रक्रिया चलति एव। अर्थात् वयं शरीरात् न हन्तव्यं, वयं मनसि कोलाहलं करणीया। तो इति वार्ता अद्य आसीत्। अहं चिन्तयामि सर्वे जनाः अत्र उक्तवन्तः। यदि भवन्तः किञ्चित् वक्तुं न इच्छन्ति, तर्हि सारांशरूपेण उक्त्वा अधुना विरमामः। आम्। अस्तु मित्राणि, तो अद्य वयं माता कुष्माण्डा विषये वार्तां कृतवन्तः। माता कुष्माण्डा सूर्यवत् सम्पूर्ण विश्वे प्रकाशं करोति। अहम् एतदेव मातरं प्रति निवेदनं करोमि कि हे माता, यत् अपि अन्धकारम् अस्माकं जीवने अस्ति, अज्ञानताया अन्धकारं, क्रोधस्य अन्धकारं, मोहस्य अन्धकारं, तृष्णाया अन्धकारं, हे माता सर्वान् अन्धकारान् कृपया हरतु अस्मात्, और अस्माकं भवतः ज्योति ददातु। वयमपि प्रकाशितं भूत्वा न केवलं स्वप्रकाशित भविष्यामः, अपितु विश्वस्य प्रकाशं करिष्यामः। आत्मनार्थं जीवलोकेऽस्मिन् को न जीवति मानवाः, परोपकार्थं ये जीवति स जीवति। अर्थात् अस्मिन् संसारे स्वस्य कृते के न जीयन्ति, सर्वे जीयन्ति, किन्तु ये जनाः, ये जन्तवः, ये जीवाः अन्येषां कृते जीयन्ति, परोपकार्थां जीयन्ति, तेषां जीवनं धन्याः सन्ति, ते एव अमराः सन्ति। तो हे माता, अस्य प्रकारस्य भावाः अस्माकं जीवनेषु, अस्माकं विचारेषु, आचारेषु, संस्कारेषु आगच्छेत् इति मातरं प्रति निवेदनमस्ति। धन्यवादः। श्वः वयं पञ्चदिवसस्य विषये वार्तां करिष्यामः। अधुना वयं समापनं करिष्यामः शान्तिपाठं कृत्वा। कोऽपि शान्तिपाठं कर्तुम् इच्छति वा?
ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्तिः शान्तिः। धन्यवादः। ओम शांति। शुभरात्रिः। पुनर्मिलामः। किं सर्वे भवन्तु पुनर्मिलामः। सुखिनः। आमां सर्वे भवन्तु सुखिनः इतस्यां पंक्त्यां सर्वे अस्ति। किं सर्वे मध्ये केवलं मानवाः आगच्छन्ति वा? अस्तु, एतेन प्रश्नेन सह एव एतेन प्रश्नेन सह एव अद्य दिवसस्य शालायाः विरामं करिष्यामः। सर्वेषां कृते हार्दिकं धन्यवादः। भवन्तः अत्र समागताः भूत्वा अनेकेषु विषयेषु वार्तां कृतवन्तः। सर्वेषां कृते मम हार्दिकधन्यवादः। पुनर्मिलिष्यामः श्वः नूतनविषयेन सह। शुभरात्रिः। नमो नमः। जयतु संस्कृतं, जयतु भारतं, जयतु विवक्षवः। नमस्कारः।